नैपुण्यता अस्ति इति कारणेन वा आगच्छति। तथैव संस्कृतभारती वदति, संस्कृतभारती संस्कृतस्य वैशिष्ट्यं न वदति, संस्कृतस्य वैशिष्ट्यस्य प्रचारार्थं न वदति, संस्कृते किमस्ति इति वदति एकं। द्वितीयं, संस्कृतं संस्कृतम् इव पश्यन्तु। ते संस्कृताన్ని సంస్కృతంగా చూడండి. మనం తెలుగులో అమ్మ అనే బదులు పిల్లలు వేరే పదం వాడడం అలవాటయ్యింది. దానికి మనం ఒప్పుకున్నాం. లౌకిక దృష్ట్యా తత్తు సమీచీనమేవ, కింటు బుద్ధి దృష్ట్యా తస్య సహకారः न भवति, विकासः न भवति। तत् कार्यं संस्कृतभारती करोति। नाम संस्कृतम् एतादृशं, संस्कृते एतादृशवाङ्मयमस्ति इत्यादि विषयान् बहवो पण्डिताः जानन्ति, निरूपयन्ति, ते अध्ययनं कृतवन्तः, अध्यापयन्ति च। किन्तु तस्य अध्ययनं किमर्थम्? तस्य अध्ययनेन किं प्रयोजनं सिद्ध्यति? इदानीं वैद्यस्य समीपं गच्छामः। वैद्यः अत्र अस्माकं करस्य मूले स्पृष्ट्वा पश्यति, प्रथमं परीक्षां करोति। एतत् सर्वं मेडिसिन् सीट् मध्ये वा कदापि वा प्रवेशं करोति, तदा वयं पश्यामः। किन्तु साक्षात् सुश्रुतसंहितायां लिखितमस्ति, करस्य अङ्गुष्ठमूले या धमनी जीवसाक्षिणी तच्चेष्टया सुखं दुःखं ज्ञेयं कायस्य पण्डितैः। लघु बालानां बालकेन्द्रे वयं पाठयामः। बालकेन्द्रे, बालकेन्द्रं नाम ये च 5 वर्षीय बालाः 10 वर्षीयाः सन्ति, तेभ्यः पाठयामः। सः जानाति, करं कराग्रे वसते लक्ष्मी, करमध्ये सरस्वती। सः पठति। करं नाम हस्तः, हस्तस्य अङ्गुष्ठः, अङ्गुष्ठस्य मूले या धमनी जीवसाक्षिणी, तस्य चेष्टा कथमस्ति, सुखमस्ति वा दुःखमस्ति वा कायः। अतः एतादृश लघु लघु पदैः, एतादृश लघु लघु वाक्यैः संस्कृतस्य विषये, संस्कृत पठन विषये रुचिम् उत्पादयति संस्कृतभारती। अस्तु, बालानां विषये संस्कृत रुचि उत्पादनं। प्रथमं रुचि उत्पादन अनन्तरमेव सः प्रवेशं करोति। यदा प्रवेशः भवति तदा उत्सुकता भवति। उत्सुकता, इतोपि किमस्ति, इतोपि किमस्ति, तदा वयम् अन्तः नेतुं शक्नुमः। इच्छाशक्तिः, ज्ञानशक्तिः, क्रियाशक्तिः भवति। तेनैव स्वस्वरूपं ज्ञातुं शक्नोति। तदेव ज्येष्ठाः वदन्ति, तदेव महान्तः पण्डिताः वदन्ति। अस्माभिः प्रथमम् इच्छायाः प्रचोदनं करणीयम्। तदर्थमेव वयं किं कुर्मः? बालकेन्द्राणि वयं चालयामः, अनन्तरं 10 दिनं शिबिरं चालयामः, अनन्तरं नैपुण्यं चालयामः, अनन्तरं शिक्षणं चालयामः, अनन्तरम् इतोपि कौशलवर्धनं चालयामः, अनन्तरं गीतासोपानं चालयामः। एतादृश कार्यक्रमाणि सर्वाणि संस्कृतभारती संस्कृतमाध्यमेन एव करोति, न तु अन्यया भाषया। भिन्नाः संस्थाः सन्ति, संस्कृतमाध्यमेन विना अन्यया माध्यमेन कुर्वन्ति, अन्यमाध्यमेन। किन्तु केवलं संस्कृतभारती तावत् संस्कृतं संस्कृतमाध्यमेन एव पाठयति, बोधयति, रञ्जयति, आनन्दयति, उत्साहयति, प्रेरयति च। यतः वयं पठामः, संस्कृते पठामः, वयं वदामः, संस्कृतभाषायां वदामः, वयं लिखामः, संस्कृतेन लिखामः, वयं शृणुमः, संस्कृतभाषायां शृणुमः, वयं पश्यामः, संस्कृतवातावरणं पश्यामः, वयं निद्रामः, संस्कृतमेव निद्रामः, वयं स्वपिमः, संस्कृतस्वप्नमेव स्वपिमः। यदा एतादृशानि कार्याणि सर्वाणि अपि संस्कृते भवन्ति, तर्हि
कथं संस्कृतस्य स्वप्नं नागच्छति, अवश्यम् आगच्छति। तत्र न कापि चिन्ता। पश्यतु, 1 घण्टा यावत् तीक्ष्णं वयं मातरं पूजयामः, श्रीमाता श्रीमहाराज्ञी इति वयं पूजयामः, 1 घण्टां यावत् पूजयामः, तदा रात्रौ अवश्यं मातुः दर्शनं भवत्येव, कथं न भवति। अतः इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या च वयं यदि संस्कृतमातुः सेवां कुर्मः अवश्यं वयं संस्कृतस्वप्नं पश्यामः अचिरात्। अतः अत्र ज्येष्ठाः ये विराजमानाः सर्वान् प्रार्थयामि, कृपया एकैकं व्यक्तिं प्रेषयन्तु संस्कृतभारती शिबिरं। अवश्यं संस्कृतभाषा वर्धते, भावी जनानां प्रति संस्कृतभाषायाः संरक्षणं भवतु। एष एव उद्देश्यः संस्कृतभारत्याः संस्कृतसप्ताहस्य निर्वहणस्य। धन्यवादाः।